जटाजूटसमायुक्तामर्धेन्दुकृतशेखरम् लोचनात्रयसंयुक्तं पूर्णेन्दुसदृशाननम् अतसी पुष्पवर्णाभं सुप्रतिष्ठं सुलोचनम् नवयौवनसम्पन्नं सर्वाभरणभूषितं सुचरोदशनं तद्वत् पीनोन्नतोपयोधरं त्रिभङ्गस्थानसंस्थानं महिषासुरमर्दिनीं मृणालायत संस्पर्श दशबाहुसमन्वितं त्रिशूलं दक्षिणे ध्येयं खड्गं चक्रं क्रमाददहं तीक्ष्णबाणं तथा शक्ति दक्षिणे सन्निवेशयेत् अधस्तान्महिषं तद्वत् द्विशिरस्कं प्रदर्शयेत् शिरश्चेदोद्भवं तद्वत् दानवं खड्गपाणिनं हृदि शूलेन निर्भिन्नं निर्जदन्त्रविभूषितं रक्तारक्तीकृतं च रक्तविस्फुरितेक्षणं वेष्टितनागपाशेन भ्रुकुटिभीषणाननं शपाशवामहस्तेन धृतकेशं च दुर्गयां वमद्रुधिरवक्त्रं च देव्याः सिंहं प्रदर्शयेत् देव्यास्तु दक्षिणं पादं शामं सिंहोपरि स्थितं किञ्चिदूर्ध्वं तथा वाममङ्गुष्ठं महिषोपरि शत्रुक्षयकरीं देवीं दैत्यादानवदर्पहं प्रसन्नवदनं देवीं सर्वकामफलप्रदं स्तूयमानं च तद्रूप मम रहि सन्निवेशयेत् उग्रचण्डा प्रचण्डा च चण्डोग्रा चण्डनायिकां चण्डा चण्डवती चैव चण्डरूपातिचण्डिका अष्टाभिः शक्तिभिष्टाभिः सततं परिवेष्टितं चिन्तये जगतां धात्रीं धर्मकामार्थमोक्षदम् ॐ ह्रीं दुर्गा वै नमः। ॐ ह्रीं दुर्गा वै नमः। ॐ ह्रीं दुर्गा वै नमः।